पिता ईश्वरः परमः कृष्णः सच्चिदानन्द विग्रहः अनादिरादि गोविन्दः सर्वकारणकारणम् चिंतामणि प्रकर्षद्मषु कल्पवृक्षा लक्षारुतेषु सुरभिरपि पालयन्तम् लक्ष्मी सहस्र शतसंभ्रम सेम्यमानम् गोविंदमादिपुरुषं तमहं भजामि वेणुं क्वनन्तम् अरविन्ददलायताक्षं बर्हावतां समसिताम्बुजसुन्दराङ्गं कन्दर्पकोटिकमनीय विशेषशोभं गोविंदमादिपुरुषं तमहं भजामि आलोरचंद्रकलसद्वनमाल्यवंशी रत्नांगदं प्रणयकेलिकलाविलाशं श्यामं त्रिभंगललितं नियतप्रकाशं गोविंदमादिपुरुषं तमहं भजामि अंगानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चरं जगन्ति आनन्दचिन्मयसरुज्ज्वलविग्रहस्य गोविंदमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभा मधुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि छन्दास्तिकोटिशतवत्सरसम्प्रगण्य वायोरदाभिमनसो मुनिपुङ्गवानम् सोऽप्यस्ति यत्प्रभवपदसीम्यविचिन्ततत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसरचयितं जगदण्डकोटि यच्छत्रितस्ति जगदण्डचयाय दन्ता अण्डान्तरस्ति परमानुचयान्तरस्तं गोविन्दमादिपुरुषं तमहं भजामि द्वावभादितदियो मनुजास्तदैवा सम्प्राप्य रूपमहिमा सनयानभूषा सूतैर्यमेव निगम प्रतिजैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि नेक्स्ट